परमशिवोऽहं तृतीयस्तरस्य सर्वेभ्यः प्रतिभागिभ्यः आशीष ददामि दीक्षां च ददामि यत् परमात्मशक्तिदीक्षयो मुमुक्षुत्वं प्रकट्यासुः दृढ निश्चयताम् अनुभूयासुः आत्मनः संभवनां जागर्यासु भवन्तः कामपि संख्यां सचेतरूपेण घोषणां कर्तुमर्हन्ति अक्षाञ्च प्रक्षिबन्तु एतेन मंत्रेण तपस्यां प्रकट्यासु तपसो हि परं नास्ति तपसा विन्दते महत् तपसा क्षीयते पापं मोदते सहदैवतैः तपसा प्राप्यते स्वर्गस् तपसा प्राप्यते यशः तपसा सर्वमाप्नोति विन्दते परम् तपसः महत् नास्ति किमपि तपसा महत्य उपलब्धयः प्रकटन्ति तपसा पापा समाप्नुवन्ति तपसा मनुष्यः देवतासु एक भवति तपसा स्वर्गं प्राप्नोति तपसा प्रसिद्धिं महिमाम् अनुग्रहं च प्राप्नुवन्ति तपसा सर्वं प्राप्नोति तपसः सर्वोत्तम ब्रह्म प्रकट भवति इति एते साक्षात् भवतः अग्ने प्रवचनाः।